हरि ओम। ओम यं मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्यः सदस्याः विद्वांसः आचार्याः गवेषकाः मार्गदर्शकाः व्यासश्री ज्ञानगंगायाः उच्छलिताः तरंगाः अस्माभिः दरीदृश्यन्ते। दिने दिने परिवर्धमानः ताः संपूर्णं विश्वं प्रति प्रयान्ति। तत्र जनाः अपि सानन्दम् आगच्छन्ति, पश्यन्ति। संस्कृतस्य या गवेषणा धारा वर्तते तां धाराम् अनुव्रजन्ति। अपि च संस्कृते यानि नवीन काव्यानि महाकाव्यानि वा सन्ति, इदानीन्तन काले आचार्याणां याः कृतयः सन्ति तासां कृतीनाम् उपरि सर्वेषां सम्यक् ज्ञानमपि भवति। एतदर्थम् अस्माकम् अयं कार्यक्रमः वयस्कानां कृते अर्वाचीनकाव्यस्य ज्ञानं, गवेषकाणां कृते गवेषणाधारायाः यात्रा, मार्गदर्शकानां कृते नवीनविषयाणाम् अन्वेषणे साहाय्यं, तथा च संस्कृतस्य महत्त्वं, संस्कृतस्य वैशिष्ट्यं, संस्कृतं विना जीवनं जीवनं नहि इति वार्तायाः प्रचारणमपि अनेनैव क्रमेण भवत्येव। इदानीं प्रायशः दिनद्वयात् दिनत्रयात् वा भवद्भिः प्रायशः फेस्बुक मध्ये दृष्टमेव यत् सर आइजाक् न्यूटन् महोदयेन विज्ञानस्य यानि नवीनतत्त्वानि आविष्कृतानि तानि सर्वमेव संस्कृतग्रन्थातेव अनुद्य ते उक्तवन्तः इति स्वीकारोक्ति कदाचित् प्रचारितो भवति। स्वीकारोक्ति कदाचित् प्रचारिता भवति इदानीं विश्वे। अतएव अस्माकं संस्कृतसाहित्यं भवति बलिष्ठसाहित्यं, संस्कृतसाहित्यं भवति वैज्ञानिकसाहित्यं, संस्कृतसाहित्यं भवति जनानां साहित्यम्। एतादृशीं रुचिं परिकल्पयितुम् इयं ज्ञानयात्रा। इदानीं विशेषतः गवेषणाक्षेत्रे ये गवेषकाः चाह गवेषिकाः आगच्छन्ति ताः तथैव विषयचयनं कृत्वा अस्माकं संस्कृतज्ञानां काव्यधारायां कथं तावत् एकस्य सुस्थस्य राष्ट्रस्य कल्पनार्थं वार्ताः वर्तन्ते, ताः वार्ताः चित्वा एव गवेषणम् अग्रे सारयन्तु। विज्ञानस्य धारा तत्रैव अस्ति, समाजरक्षणस्य धारा तत्रैव अस्ति। एकस्य राष्ट्रस्य कृते काः काः दिशः अपेक्षन्ते, कस्यां दिशि कार्यं करणीयं, केन राष्ट्रस्य समृद्धिः स्यात्, समाजस्य समृद्धिः स्यात्, मानविकमूल्यबोधस्य वृद्धिः स्यात्। तदर्थमपि संस्कृतसाहित्ये याः दिशः निर्दिष्टाः ताः दिशः अवश्यं गवेषणायाम् एव आगच्छन्तु। अद्य अस्माकं सौभाग्यं यत् अस्माकं वरिष्ठा सदस्या प्रीति पुजारा तासां जन्मदिवसः, अतः तासां जन्मदिवसस्य कृते शुभेच्छा। अपि च अस्माभिः सह संयुक्ताः सन्ति लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागीयाः अध्यापिकाः, युवत्यः,
गवेषिकाः अलङ्कारशास्त्रे कलस्पर्शिण्यः विदुषे। बी कामाख्यम्मा महोदयायाः इतः पूर्वम् एकं व्याख्यानम् अस्माभिः कृतम्। इदानीं तु तासां मुखारविन्दात् वयं शुष्यामः प्रभुदत्तमिश्रस्य कृतिषु गवेषणाधारा। अतः प्रभुदत्तस्वामिनः कृतिषु गवेषणाधारा एकः नवीन विषयः। तं विषयम् उदरीकृत्य ताः वदिष्यन्ति। संयोजकत्वेन अस्माभिः संयुक्ताः सन्ति प्रशांत कुमार महला महोदय, वरिष्ठाः शाब्दिकाः एवं रसतत्त्वज्ञाः। अस्माकं तु मार्गदर्शकाः भवन्ति सम्पूर्ण विश्वस्य सर्वतन्त्र स्वतन्त्राः संस्कृत विद्वांसः। भारतायनं विश्वायनं प्रमुख साहित्य कृतीनां रचयितारः आचार्य हरेकृष्ण सत्पथि महोदय ते आगत्य अस्मान् प्रोत्साहयन्ति, अस्मान् मार्गं दर्शयन्ति। अपि च तैः सह रसाल मार्गेण अस्मान् उत्साहयितुम् आगताः सन्ति आचार्य प्रमोद चंद्र मिश्र महोदय। स्वागत भाषणार्थं दुर्गाशरण रथ महोदय शृंगेरीतः एव समागताः सन्ति वैदिक नंदी वाक्यार्थम्। आचार्य उमाकान्त पंडा वेदव्यास सन्ति धन्यवादार्पणार्थम्। तथैव अन्ये वयं सर्वे श्रोतारः अत्र पोषित्वा काव्यामृतं पास्यामः। संस्कृतस्य सुरक्षार्थं गवेषणाधारा कीदृश्यः भवेयुः तस्मिन् विषये अपि चर्चां करिष्यामः। अस्तु, इदानीमम् अनुरुन्धे यत् दुर्गाशरण रथ महोदय वैदिक नंदी वाक्यम् उपस्थापयन्तु। आचार्य हरिकृष्ण सत्पथि महोदय अपि समागताः सन्ति। अतः झटित्येव कार्यक्रमम् अग्रे सारयिष्यामः। दुर्गाशरण रथ महोदय सम्प्रार्थ्यन्ते नन्दिवाक्यम् उपस्थापयन्तु। ततः तु अस्माकं तु सिद्धाः सेनाध्यक्षाः सन्ति प्रशांत कुमार महला महोदयः झटित्येव कार्यं ते अग्रे सारयिष्यन्ति। अस्तु, श्री गुरुभ्यो नमः। हरिः ओम्। प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु अर्यमणं बृहस्पतिभिन्द्रन्दानाय चोदया उवाचं विष्णुगो सरस्वती सवितारं च वाजिनम्। हरिः ओम्। ओ नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य कार्यक्रमस्य अर्वाचीन काव्य विमर्श इत्याख्यस्य कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतमातुः योग्यपुत्रेषु अन्यतमाः अस्माकम् आचार्याः हरेकृष्ण सत्पथि महोदयाः, येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति, जे प्रति रविवासरम् अस्माकं कार्यक्रमे आगत्य आमन्त्रणं स्वीकृत्य कार्यक्रमस्य प्रारम्भे आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं ते प्रतिपादयन्ति। तेषां महोदयानां सभापतीनां कार्यक्रमस्य प्रारम्भे आदौ अहं व्यासश्री परिवार पक्षतः स्वागतं करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्माभिः सह ये संयोजिताः सन्ति अस्माकं वरिष्ठाः आचार्याः, अस्माकं समेषां गुरवः आचार्याः, साहित्यशास्त्रेषु कृतभूरि परिश्रमाः, तत्र योगशास्त्रे अपि तलस्पर्शिणः विद्वांसः, रससिद्धाः आशुकवयः विद्वत्तल्लजाः अस्माकं नमस्याः वरेण्यः गुरवः प्रमोदचन्द्र मिश्र महोदयाः। ते प्रमोद मनसा समेषां कार्यक्रमस्य प्रारम्भे स्वागतं कुर्वन्ति, अपि च प्रस्तावनाम् उपस्थापयन्ति। ते अस्माकं समेषां वन्दनीयाः। महत् सौभाग्यं ते अस्माकम् आमन्त्रणं स्वीकृत्य वर्षीयांशः विद्वांसः अस्माकम् आमन्त्रणं स्वीकृत्य
प्रतिरविवासरम् अस्माभिः सह संयोजिताः सन्ति इति हेतोः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अपि च व्यासश्री परिवार पक्षतः गुरुचरणानाम् अभिवन्दनं करोमि। पुनश्च अस्य कार्यक्रमस्य जे भवन्ति पृष्ठपोषकाः, जे भवन्ति समन्वयकाः, भवन्तः जानन्ति सर्वे ते कथं छात्राणां कृते कार्यं कुर्वन्ति, छात्राणां कृते दत्तप्राणाः, छात्रवत्सलाः यत्र कुत्रापि तिष्ठन्तु नाम प्रतिरविवासरं नूतनं कार्यक्रमं नीत्वा उपस्थिताः सन्ति अस्माकं समीपे। ते भवन्ति आशुकवयः, विद्युत्तल्लजाः, प्रसिद्धाः आलङ्कारिकाः, श्रीमन्तः डॉक्टर बुद्धेश्वर षडङ्गी महोदयाः। तेषामपि कार्यस्य प्रारम्भे अहं व्यासश्री परिवार पक्षतः स्वागतं करोमि। कार्यक्रमस्य प्रारम्भे ये नान्दीवाक्यम् उपस्थापयन्ति ते भवन्ति अस्माकं दुर्गाशरण रथ महोदयाः। ते शृङ्गेरीतः संयोजिताः भवन्ति। कार्यक्रम यथा निर्विघ्नेन परिसमाप्तिः भविष्यति तदर्थं ते वैदिकमङ्गलाचरणं कुर्वन्ति इति हेतुः तेषामपि व्यासश्री परिवार पक्षतः स्वागतं करोमि। पुनश्च महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य जे अद्य उपस्थिताः सन्ति आधारपुरुषत्वेन मुख्य आलोचिकात्वेन जे अस्माभिः सह अद्य उपस्थिताः सन्ति ताः भवन्ति बी कामाख्यामा। ताः भवन्ति तत्र लाल बहादुर शास्त्री संस्कृत नेशनल संस्कृत यूनिवर्सिटी तत्र केन्द्रीय विश्वविद्यालयस्य संस्कृत केन्द्रीय विश्वविद्यालयस्य साहित्य विभागस्य सहायिका अध्यापिकात्वेन कार्यं कुर्वन्ति। साहित्यशास्त्रेषु कृतभूरि परिश्रमाः यथा भवन्तः अस्माकं समन्वयकाः उक्तवन्तः ताः भवन्ति गवेषिकाः, छात्रवत्सलाः इति हेतुः तासामपि कार्यक्रमस्य प्रारम्भे अहं व्यासश्री परिवार पक्षतः स्वागतं करोमि। तासाम् अद्य आलोच्य विषयः वर्तते पंडित प्रभुदत्त स्वामी कृतिषु गवेषणाधारा। अयं विषयः अपि अस्माकं समेषां कृते नूतनतया विद्यते। नूतनः अस्माकं ये गवेषकाः सन्ति, ये मार्गदर्शकाः सन्ति ते अवश्यमेव जानीयुः प्रभुदत्त स्वामिनः काः कृतयः सन्ति, तत्र कथं गवेषणा कर्तव्या अस्मिन् विषये वयम् अद्य शृण्मः। पुनश्च अत्र जे सर्वे उपस्थिताः सन्ति समेषाम् औपचारिक स्वागतं कर्तुम् इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोदचन्द्र मिश्र महोदयान्। ते कृपया स्वागतं कुर्वन्तु अपि च अस्माकं कृते आशीर्वचनं प्रयच्छन्तु इति। आचार्याः। चतुर्मुख मुखं भोज वनहंस वधर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परम वंदनीयाः सहस् व्यासश्री परिवारस्य मुख्याः अस्माकं सभायाः अध्यक्ष महोदयाः, वंदनीयाः आचार्याः, हरे कृष्ण शतपथि महाभागाः, उपस्थिताः समग्र धरणीतलस्य संस्कृत प्रियाः विद्वांसः। अस्माकं परमं सौभाग्यम् एवं भूतः कश्चित् अपूर्वः कार्यक्रमः प्रति रविवासरं क्रियते। अपूर्वः कार्यक्रमः इति कथम् उच्यते? यतः सर्वदा नवीनता अत्र दृश्यते, पुनश्च समयानुवर्तिता दृश्यते। चतुर्थं वादनं नाम चतुर्थं वादनं। तस्मिन् काले अवश्यं वयं श्रोष्यामः संस्कृत जगतः कामपि अपूर्वां वार्तां
न केवलं श्रोष्यामः ज्ञास्यामः यथा क्षणे क्षणे जन नवतामुपैति तदेव रूपं रमणीयतायाः इदमेव रूपं प्रतिक्षणं जन नवतामुपैति इति अस्माभिः सर्वैः ज्ञातम् अत्रापि दृष्टम्। गत रविवासरे वयम् अपूर्वं विषयं सर्वे श्रुतवन्तः। रामभद्राचार्य स्वामिनाम् अद्य तु तथा अपूर्वाणां विदुषां विषये अवश्यं कामपि आलोचनां श्रोष्यामः। अस्य कार्यक्रमस्य जे अध्यक्षाः सन्ति ते अस्माकं सौभाग्यात् अस्माभिः प्राप्ताः। समग्र विश्वं जेषां कण्ठतः किमपि श्रोतुं तत्परं दृश्यते सः आचार्याः हरे कृष्ण शतपथि महोदयाः अत्र अध्यक्षतां कुर्वन्ति। जेषां सम्भाषणं श्रोतुं विबुधा भुवि तत्पराः तेस्माकम् अध्यक्षवराः कीर्तिराजिषु भास्वराः एवं भूताः विद्वत्तल्लजाः अस्माकम् अध्यक्षतां कुर्वन्ति। तेषाम् आदौ वयं स्वागतं कुर्मः। धन्यानां कृतपुण्यानाम् अध्यक्षाणां सुचेतसां सश्रद्धं स्वागतं कुर्वे श्रीहरे कृष्ण धीमताम्। एवं भूतानां विद्वद्वराणाम् आदौ वयं स्वागतं कुर्मः। अद्य यः विषयः वर्तते व्यासश्री ज्ञानदीप व्याख्यानमालायाः द्वितीयार्धस्य अर्वाचीन काव्यविमर्शे पंचषष्टितमः भागः। तत्र विषयः अस्ति पंडित प्रभुदत्त स्वामी कृतिषु गवेषणाधारा। सर्वदा सर्वथा नवीनाः विषयाः अत्र अस्माकं दृष्टिपथं समायान्ति। तथा प्रभुदत्त स्वामिनां कृतिषु गवेषणाधारा इति विषयम् आधारीकृत्य अद्य अस्माकं या मुख्यवक्त्री बी कामाख्याम्मा महोदया तासां कृते वयं स्वागतं सुस्वागतं व्याहरामः। ताः सहाचार्याः सन्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य लाल बहादुर शास्त्री नामकस्य दिल्लीस्थस्य। कामाख्याम्मा सुविदुषी मुख्यवक्त्री सभांगणे स्वागतं स्वागतं तस्या व्यासश्री ज्ञानमण्डपे। व्यासश्री ज्ञानमण्डपः अयम्। अस्मिन् ज्ञानमण्डपे वयं तासां स्वागतं कुर्मः। सर्वदा नवीनस्य ज्ञानस्य प्राप्तिः अस्मात् मण्डपादेव भवति। अत्र ये संयोजनां कुर्वन्ति ते सन्ति प्रशांत कुमार महला महोदयाः आचार्याः रायगंज विश्वविद्यालयस्य। ते प्रशान्तः अतीव शांत भावेन एवं संयोजनां कुर्वन्ति येन वयं सर्वे अपि शान्ताः भवामः। सर्वेषाम् उद्विग्नता दूरी भवति। तादृशानां संयोजकानां वयं स्वागतं कुर्मः। प्रसन्ता सन्तरूपाजे महलाख्या बुधोत्तमाः सादरं स्वागतं तेषां योजकानां। समन्वय कार्ये धुरन्धराः अस्माकं बुद्धेश्वर संज्ञाः सन्ति। अस्य कार्यक्रमस्य प्राणभूताः सर्वदा निरन्तरं यतन्ते कथमीदृशः कार्यक्रमः पूर्णताम् अवश्यं प्राप्नुयात्। अतः तेषां वयं स्वागतं कुर्मः। बुद्धेश्वरा शुभधियः समन्वयन कोविदाः। समन्वयन कोविदाः इमे कदाचित् जो जनान् संयोजयन्ति पश्चिमबङ्गतः, कदाचित् दिल्लीतः, कदाचित् हैदराबादतः, कदाचित् श्रीक्षेत्रतः, कदा कस्मात् स्थानात् कः विद्वान् आगमिष्यति इति संयोजन कोविदाः एव जानन्ति। अतः बुद्धेश्वरा शुभधियः समन्वयन कोविदाः सस्नेहं स्वागतं तेषां बुधानां शुद्धचेतसाम्। एवं भूतानां विद्वद्वराणां वयं स्वागतं कुर्मः। पुनश्च स्वागतं कुर्मः
सर्वेषां समग्र राष्ट्रस्य नहि समग्र धरणीतलस्य ये संस्कृतप्रियाः विद्वांसः सन्ति ते यथाकालम् आगत्य पृच्छन्ति अतः वै संस्कृतवाक्प्रिया बुधा प्रणयाज्ये सदसीह संगतः भवतां लसतां सुचेतसां विदुषां स्वागतमत्र भूरिशः अत्र भवतां सर्वेषां भूरिशः स्वागतं न तु एकवारं जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवतां प्रेरणया वयम् अनुप्रेरिताः सर्वे भवताम् आशीर्वादेन भवतां प्रस्तावनया अयं कार्यक्रमः अग्रे गच्छतु। कार्यक्रमः यथा निर्विघ्नेन परिसमाप्तिर्भवतु इति अस्माकं प्रार्थना अस्तु। इदानीं भवन्तः जानन्ति अस्माकं सभापतयः आचार्याः हरेकृष्ण शतपथी महोदयाः अस्माभिः सह संयोजिताः सन्ति। ते अस्य कार्यक्रमस्य उद्देश्यं रहस्यं अस्माभिः किं करणीयं संस्कृतस्य उन्नतये प्रचारार्थं ते अस्मिन् विषये कथयिष्यन्ति। अपि च अस्माकं समेषां कृते आशीर्वचनं दास्यन्ति। अतः इदानीम् अहम् अनुरुन्धे आचार्यान् हरेकृष्ण शतपथी महोदयान् कृपया अस्य कार्यक्रमम् उद्दिश्य भवतः आशीर्वचनं प्रयच्छन्तु इति। आचार्य। धन्यवादाः प्रशांत कुमार महला महोदयाः। सर्वेभ्यः नमो नमः। उपस्थितेभ्यः ज्येष्ठेभ्यः कनिष्ठेभ्यः। अद्य अस्माकं परमं सौभाग्यं यत् अस्माकं स्वकीय गुरुकुलस्य विदुषी कन्या बी कामाख्यामा आधार पुरुष रूपेण स्वकीयम् अभिभाषणं प्रदास्यति इति मम मनसि महान् आनन्दः। यद्यपि सा सम्प्रति लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागे प्रोफेसर रूपेण कार्यं करोति, तथापि कामाख्यामा भवति मम सम्पत्तिः, अस्माकमेव सम्पत्तिः, तिरुपतेः सम्पत्तिः। अतः सा अद्य पंडित प्रभुदत्त स्वामी कृतिषु गवेषणाधारा इति एकं नवीनं विषयम् आधारीकृत्य अस्माकं सर्वेषां लोचनोन्मोचनं करिष्यति इति महान् प्रमोदः। अस्माकं तु लक्ष्यं तदेव विद्यते, आभिमुख्यं तु तदेव विद्यते। जे कवयः, जे च लेखकाः, जे च साहित्यकाराः परदायाः अन्तराळे स्थित्वा बहु कार्यं कुर्वन्तः सन्ति वा कुर्वन्तः आसन्, तेषां यथा दृष्टिगोचरीभूतत्वं भविष्यति तदर्थम् अस्माभिः अयं प्रयासः क्रियते। प्राचीनानां काव्यानां ग्रन्थानां प्रबन्धानां विषये अस्माभिः बहु आलोचनं कृतम्। शताधिकानि भाषणानि एव अत्र प्रस्तुतानि। तथैव सम्प्रति तु अर्वाचीनानाम् आधुनिकानां लेखकानां साहित्यकाराणां सारस्वत साधकानां प्रसंगे आलोचनं क्रियते। इतः एव ज्ञातुम् अस्माभिः शक्यते यत् संस्कृतस्य या गंगाधारा बहु प्राचीन कालादेव प्रवहमाना आसीत्, सा कथम् अव्याहत रूपेण निर्विघ्नतया अद्यापि धरातले प्रवहमाना सर्वेषां दृष्टिम् आकर्षयति इति तत्त्वं प्रमाणयितुम्। पुनः सा धारा अद्यापि न अप्रासंगिकी वा मलिना भवति वा क्षीयमाना भवति। अतः सम्प्रत्यपि विज्ञान युगे संस्कृतमाधारीकृत्य वा संस्कृत भाषायां यानि काव्यानि वा जे ग्रन्थाः विरच्यन्ते, तेषां ग्रन्थानां वा काव्यानां कियती प्रासंगिकता विद्यते। यदि तुलनात्मक गवेषणा द्वारा तदेव अस्माभिः प्रतिपादयितुं शक्यते इति मुख्यम् आभिमुख्यं भवति। अतः आधुनिकाः यदा आलोच्यन्ते
तदा अस्माकं भविष्य साहित्यकाराणां कृते महान् प्रभावः तत्र पतितः अवलोक्यते। एतदर्थम् अस्माभिः अयमेव महान् कार्यक्रमः आयोज्यते। अयं कार्यक्रमः अस्य कार्यक्रमस्य आयोजनार्थं सर्वदा अस्माकं संयोजकाः समन्वयकाः बुद्धेश्वर षडङ्गी महोदयाः एव प्रयत्नशीलाः सन्ति। तेभ्यः अहं साधुवादं समर्पयामि। प्रमोद चंद्र मिश्र महोदयानां सर्वदा एव शुभाकांक्षा अस्माकम् उपरि, अस्माकं व्यासश्री परिवारस्य उपरि एव अस्ति। एतदर्थं ते अस्माकं वन्दनार्हाः अभिनन्दनार्हाः एव भवन्ति। अन्ये ये कनिष्ठाः ज्येष्ठाः वरिष्ठाः श्रेष्ठाः विद्वांसः अत्र संयुक्ताः भवन्ति, ते तु अस्माकं सर्वे एव सम्पत्ति स्वरूपाः। ते अस्मान् प्रोत्साहयन्ति, सर्वदा एव अस्माभिः सार्धं स्थित्वा अस्माकं कार्यक्रमस्य पर्यवेक्षणं कुर्वन्ति। ते अपि उपकृताः भवन्ति, लाभान्विताः भवन्ति, जे सर्वे जे संयुक्ताः भवन्ति। कुतः शिक्षा बारंबार अहं कथयामि, शिक्षा वा विद्या शिक्षा एका जीवन व्यापिनी प्रक्रिया। लर्निंग इज ए लाइफ लॉन्ग प्रोसेस। यावत् जीवेत् सुखम तत्र यथा ज्ञानार्जनम भवेत् तदर्थम अस्माभिः प्रयत्नः विधातव्यः। न कोऽपि न अस्माभिः वक्तुं न शक्यते यत् केवलं ये गुरवः अस्मान् पाठितवन्तः त एव अस्माकं गुरवः। जीवनस्य प्रतिपर्यायं ये जनाः अस्माकं दृष्टिपथगोचरीभूताः भवन्ति ते सर्वे अस्माकं गुरवः। केवलम् अस्माकं शिक्षायाः कृते, विद्यार्जनस्य कृते यदि श्रद्धा अस्ति, आग्रहः अस्ति, उत्कण्ठा विद्यते तर्हि वयं सर्वदा प्रतिक्षेत्रमपि, प्रति समयं, प्रतिदिनं, प्रतिकालं, प्रतिमुहूर्तम् अस्माभिः विद्यार्जनं कर्तुं शक्यते। दी कामाख्यामा भवति एका विदुषी यस्या भाषणेन वयं सर्वे अद्य उपकृताः भविष्यन्ति। कामाख्यामायाः कृते मम आशीर्वादः, मम शुभाकांक्षाः, शुभाशंसा। सा अग्रे सरतु। साहित्य प्रसंगे सा तु आलंकारिक शिरोमणि, आलंकारिक अलंकार शास्त्रे तस्या यथा निपुणता विद्यते, काव्य शास्त्रेपि तथैव निपुणता। भाषण प्रसंगे, उपस्थापन शैली प्रसंगे तथैव तस्य मधुरता, चातुर्यं, माधुर्यं, लालित्यमपि अस्ति। आगच्छन्तु सर्वे, काल विलंबं न करिष्यामः। सर्वे वयं श्रोष्यामः कामाख्यामायाः यद् अभिभाषणं पंडित प्रभुदत्त स्वामी कृतिषु का गवेषणाधारा सम्प्रति प्रचलति, का गवेषणाधारा आसीत्। किमर्थं प्रभु तेषां काव्यानां, तेषां कृतीनाम् एव आलोचनम् अस्माभिः कर्तव्यं, का प्रासंगिकता विद्यते इति अमुम् अंशम् आधारीकृत्य ते तास्तु अतीव सुन्दरतया स्वकीयं भाषणम् उपस्थापयिष्यन्ति। पुनरेकवारं तस्यै मम शुभाकांक्षां विनिवेद्य ये वरिष्ठाः अद्य उपस्थिताः तेभ्यः सर्वेभ्यः नमो वाकं विनिवेद्य कनिष्ठेभ्यः पुनरेकवारं शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। विरचितं भवति तत्र कः कविः, तत्र कवेः किम् आशयः वर्तते, तेषाम् आशयानां, तेषां काव्यानां चर्चा अत्र कार्यक्रमे भवति। अस्य कार्यक्रमस्य एतदेव लक्ष्यं। भवन्तः उक्तवन्तः वयम् उत्साहेन साग्रहेण यदि कार्यं कुर्मः, गवेषणां कुर्मः तर्हि भारत न केवलं संस्कृतस्य, भारतवर्षस्यापि उन्नतिः भविष्यति। एतत् अत्र नास्ति सन्देहस्य लेशः। इति हेतोः भवता चरणकमलयोः व्यासश्री परिवार पक्षतः साधुवादं भवतां चरणकमलयोः नतिततिः विनिवेद्य अग्रे गच्छामः। यथा भवन्तः श्रुतवन्तः
अस्माकम् अत्र ये आचार्याः संयोजितवन्ति तत्र अस्माकं प्रमोदमिश्रमहोदयः ते साक्षात् सरस्वती विराजते। ते यत्किमपि किमपि कथयन्ति तत्तु कवितारूपेण अस्माकं समीपे आगच्छति इति हेतोः तेषामपि पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। अद्य अस्माभिः सह बहवः आचार्याः दर्शकाः तत्र विद्वांसः संयोजिताः सन्ति। तत्र श्री ललिताराणी महोदयाः तिरुपतितः संयोजिताः सन्ति। तत्र डॉक्टर सोनाली देई महोदयाः संयोजिताः सन्ति। पुनश्च मंजूषा चन्ने महोदयाः महाराष्ट्रतः संयोजिताः सन्ति। गतिकृष्ण पाणिग्राही महोदयाः अस्माकम् अनुजकल्पाः तत्र झारखण्डतः संयोजिताः सन्ति। तत्र कुलदीप कुमार महोदयाः दिल्लीतः पुनश्च केरलतः संयोजिताः सन्ति। नारायण नम्बूदरी महोदयाः तत्र अस्माकं संस्कृत एक्सप्रेस रूपेण विख्याताः सुख्याताः आचार्याः सत्यनारायण आचार्य महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। पुनश्च बहवः गवेषकाः अस्माकं कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदयाः अपि संयोजिताः सन्ति। समेषाम् अत्र कार्यक्रमस्य प्रारम्भे अहं साधुवादं स्वागतं करोमि। तर्हि इदानीं समयः सञ्जातः, तर्हि आगच्छन्तु सर्वे वयं मिलित्वा श्रोष्याम तत्र पंडित प्रभुदत्त स्वामी कृतिषु गवेषणाधारा। यथा भवन्तः श्रुतवन्तः अद्य अस्माकं मुख्याः आलोचकाः सन्ति तत्र बी कामाख्याम्मा। तासां कृति, तासां वैशिष्ट्यं, तासां महत्त्वं विषये अस्माकम् आचार्याः सम्यक् उक्तवन्तः। तर्हि तासामपि अत्र कार्यक्रमस्य प्रारम्भे स्वागतं करोमि व्यासश्री परिवारपक्षतः। तर्हि महोदयाः भवतीनां प्रबन्धम् उपस्थापयन्तु इति आचार्यः। ओंकारं बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष महेश्वरी, रक्ष रक्ष महेश्वरी। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र द्वारा शतव्याख्यानमाला प्रचलति इति सर्वैः विदितविषयः एव। अस्यामेव परम्परायाम् अर्वाचीन काव्यमाला इति तदन्तर्गते अद्य मया चितः विषयः पंडित प्रभुदत्त स्वामी विरचित कृतिषु गवेषणाधारा इति। अस्यां सभायां बहूनां विश्वविद्यालयानां भूतपूर्व कुलपतयः यशस्समृद्धाः सर्वत्र व्याप्त कीर्तयः आचार्याः हरे कृष्ण शतपथि महाभागाः वर्तन्ते सभापतित्वेन। तेषां मुखात् मम नाम श्रुत्वा वस्तुतः ममत्व भावना तैः प्रकटिता। तच्छ्रुत्वा मोमुद्यते मे मनः। अतः तान् मनसा सभक्ति प्रणमामि। पुनः अस्य कार्यक्रमस्य प्रस्तावकाः आचार्य प्रमोदचन्द्र मिश्र महाभागाः आसु कवयः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः तेषां पाण्डित्यं सर्वैः अनुभूतः विषयः एव। अतः तान् अहं नौमि। पुनः डॉक्टर बुद्धेश्वर षडङ्गी महाभागाः साहित्यिकाः आसु कवयः कविमूर्धन्याः वर्तन्ते। तान् अहं नमस्करोमि। पुनः अस्य कार्यक्रमस्य संचालकाः समन्वयकः आचार्याः प्रशांत तत्र संस्कृत एक्सप्रेस इति नाम्ना अत्यन्तं प्रसिद्धाः वर्तन्ते। अस्मदाचार्याः अत्र विराजन्ते। तत्तत् विश्वविद्यालयेयाः आचार्याः अत्र विराजन्ते। तान् सर्वान् अहं सभक्ति प्रणमामि। अद्य चितः विषयः पंडित प्रभुदत्त स्वामी कृतिषु गवेषणाधारा इति।
आदौ कविपरिचयं पश्यामः। अस्य जन्म प्रभुदत्तस्वामिनः जन्म 1893 तमे वर्षे वैशाखपूर्णिमायाम् उत्तरप्रदेशे विद्यमान मेरठ जनपदे तस्य जन्म जातम्। उत्तरप्रदेशे मेरठ इति जनपदं वर्तते, तत्रैव तेषां जन्म जातम्। माता मनुदेवी, पिता प्रतापदत्तः। तेषां परिवारः वैष्णव संप्रदाय परिवारः। तस्मिन् वंशे अनेके विद्वांसः समुत्पन्नाः वर्तन्ते। आचार्य प्रवराः व्याकरण साहित्य शास्त्रेषु अत्यन्तं निष्णाताः। पुनः श्री विश्वेश्वर संस्कृत विश्वविद्यालये उपप्रधानाचार्यरूपेण तैः कार्यं कृतं। पुनः साहित्य विभागाध्यक्षरूपेणापि तैः कार्यं कृतम्। एवं संक्षिप्त परिचयमेव दास्यामि। कृतिषु विस्तृति विचारं कुर्मः वयं। पुनः तेषां कृतयः पूर्वभारतं मौरिचन्द्रोदय महाकाव्य, पूर्वभारतं मौरिचन्द्रोदयम् इति महाकाव्यद्वयम्, रामार्चा कुसुमाञ्जलिः इति स्तोत्रकाव्यम् एकम्, देवकी देवनम् इति एकं खण्डकाव्यम्, श्रीकृष्णबोधस्तवामृतम् इति एकं स्तोत्रकाव्यम्, बोधिसत्वस्य समीक्षा इति एका कृतिः, अनामा इति नाम्ना हिंदी काव्यम् एकं रचितम्। पुनः भर्तृहरि तस्य नीतिशतकस्य व्याख्या अपि वर्तते। पुनः एतावन्तयः एतेषां वर्तन्ते। संक्षिप्त परिचयम् एकैकस्य काव्यस्य संक्षिप्त परिचयं सर्वादौ वयं पश्यामः। पूर्वभारत महाकाव्यम्। अस्मिन् महाकाव्ये 21 सर्गाः वर्तन्ते। अत्र आहत्य 1415 श्लोकाः सन्ति। अत्र कथावस्तु इत्थं वर्तते। प्रधानतया प्राचीन भारतस्य यशसः वर्णनम् अस्मिन् महाकाव्ये वर्तते। मनुप्रभृतिभिः मान्यैः भुक्ताधरा भारतीय पाश्चात्यैः आक्रान्ता इति सर्वविदिता विषयः एव। सर्वप्रथमं ग्रीक देशवासिना प्रचण्ड शासकेन जगज्जिगीषुणा अलक्षेन्द्रेण, अलक्षेन्द्रः नाम अलेक्साण्डर् महाभागः, भारतीय धरा आक्रमणीया इति सेनया सहाय आगतवान् अस्ति। तस्मिन् समये गान्धारराजेन अम्बि नामकः राजा अलेक्साण्डर् कृते साहाय्यं करोति। अर्थात् देशद्रोद्धारः एतादृशाः भवन्ति। तस्मिन् समये पुरोहस्तेन अलेक्साण्डर् महोदयः पराजयं प्राप्नोति। सा कथा अस्मिन् पूर्वभारत महाकाव्ये सा कथा वर्णिता वर्तते। अत्र प्रधानांशाः भारतदेशस्य पूर्ववैभवम्, एकात्मता भावः, देशभक्ति प्रबोधाः तत्र तत्र वर्तन्ते। पुनः राजनीतिः, कर्तव्यबोधनम् इत्यादयः अनेक अंशाः पूर्वभारत महाकाव्ये वर्णिताः वर्तन्ते। अनन्तरं देवकी देवनम् इति एकं खण्डकाव्यम्। तत्र अस्मिन् व्याख्या अपि सुप्रसिद्धा वर्तते एतेषां। पुनः एतदतिरिच्य प्रभुदत्तस्वामिनः नैकाः कविताः तत्तत् प्रसङ्गेषु प्रस्तुताः समये समये पत्रिकासु प्रकाशिताः उपलभ्यन्ते। तत्र सर्वासु एतासु कवितासु समग्र भारतस्य राष्ट्रैक्य भावनायां आस्था स्फुटा भवति। तत्र कविताः एकता इति कविता, बह्व्यः कविताः अत्र वर्तन्ते। अद्य विशिष्य सर्वेषां विचारं कर्तुं वयं न शक्नुमः। अतः मौरिचन्द्रोदयम् इति एकं महाकाव्यं वर्तते। तस्य विषये किञ्चित् आलोचनां कुर्मः। मौरिचन्द्रोदय महाकाव्ये 21 सर्गाः वर्तन्ते। काव्यस्य आरम्भे स्वयं कविः लिखति, काव्ये 21 महाघटाः पूर्णाः सञ्जाताः इति स्वयं कविः लिखति। पुनः अत्र आहत्य 1145 श्लोकाः सन्ति। अत्र प्रधान इतिवृत्तं मौर्यवंशस्थापकस्य चन्द्रगुप्तस्य चरितम्। चन्द्रगुप्तः हीनदशायां समुत्पन्नः,
तस्य पिता नन्दः, परन्तु माता एका दासी वर्तते, अतः दासीपुत्रत्वात् सः वृषलः जातः, शूद्रः जातः इति ऐतिह्यं वदति। एतत् सर्वं इयमेव कथा स्वीकृत्य कविना वर्णिता वर्तते। कथायां तत्र तत्र परिवर्तनमपि दृश्यते। वस्तुतः अत्र प्रधानतया वर्णिताः विषयाः एते वर्तन्ते। किं मूलं मौर्यवंशस्य मौर्यवंशस्य किं वर्तते, कुत्र कस्याम् अवस्थायाम् अयं चन्द्रगुप्तः जनिं प्राप्तवान्, तस्य शैशवं कथमासीत्, यौवनं कथमासीत्, मगधेश्वरेण नन्दराजेन सह तस्य सम्बन्धः कः सम्बन्धः आसीत्, चाणक्येन सह कथं तस्य समागमः सञ्जातः, पुनः चाणक्य चन्द्रगुप्ताभ्यां कया रीत्या मगधसाम्राज्यं हस्तीकृतम्, एते विषयाः प्रधानतया अत्र वर्णिताः वर्तन्ते। एते कविः स्वयं लिखति, एतेषु विषयेषु इतिहासविदां बुद्धिः सन्देहपूरितमेव, एतेषां सन्देहः अस्य ग्रन्थस्य पठनेन जायते इति स्वयं कविः लिखति। पुनः अस्य काव्यस्य संक्षिप्तपरिचयं वयं कथापरिचयं वस्तु नेता रसः इति विषयत्रये वयं विचारं कुर्मः। पुनः प्रथम सर्गे पिप्पलीवनम् इति एकं वनं भवति। तं पिप्पलीवनं मुरः इति एकः भूपतिः, एकः राजा पिप्पलीवनं प्रशासति। तस्य पिप्पलीवनस्य परितः शबराः वसन्ति। ते सर्वेपि शबराः वारं वारम् आगत्य पिप्पलीवन प्रजान् लुण्ठन्ति, वारं वारं पीडयन्ति। एकदा एते सर्वेपि पिप्पलीवन प्रजाः सर्वे सम्भूय राज्ञः मुरस्य समीपम् आगत्य, अयि भोः, हे राजन्, अयं प्रदेशः अयं प्रदेशे उपद्रवाः आयान्ति, शबराः अस्मान् वारं वारं लुण्ठन्ति, अतः प्रथम सर्गे। अतः तत्र अत्यन्तं रोचकाः श्लोकाः वर्तन्ते। ते पृच्छन्ति, अशान्तेः स्थले वासः मनक्षोभाय सन्ततम्। यत्र अशान्ति, यस्मिन् स्थाने अशान्तिः भवति तस्मिन् स्थाने वासः सर्वदा क्षोभाय भवति। अतः अमुं प्रदेशं त्यक्त्वा अन्यत्र यास्यामः इति ते प्रार्थनां कुर्वन्ति। पुनः वदन्ति, उपद्रुतभुवत्यागे लघुत्वं न मनस्विनः, सिंहोऽपि जहात्येव वनं नित्यमुपद्रुतम्। इत्युक्ते मातृभूमिः कदापि न त्याज्या। एवं मातृभूमिं त्यक्त्वा अन्यत्र वयं यास्यामः चेत् अस्माकं कीर्तिः कलङ्किता भवति, अतः अन्यत्र न यास्यामः इति राजा वदति। तच्छ्रुत्वा प्रजाः वदन्ति, उपद्रुतभुवस्त्यागे लघुत्वं न मनस्विनः, सिंहोऽपि जहात्येव वनं नित्यमुपद्रुतम्। यत्र नित्यम् उपद्रवाः भवन्ति तं प्रदेशं सिंहः अपि त्यजति, अतः तस्मिन् विषये लघुत्वं न भवति, अतः अमुं प्रदेशं त्यक्त्वा अन्यत्र यास्यामः इति प्रजाः वदन्ति। पुनः राजा वदति, एको नखायुध अनेकैः धन्विभिश्चेत् अनुद्रुतः वनान्तरं याति सिंहस्तत्र न विस्मयः। यदि अनेकैः धन्विभिः उपद्रुतः चेत् तं प्रदेशं सिंहः त्यजति, तत्र लघुत्वं नास्ति। परन्तु एते अत्यन्तं कुत्सिताः शबराः, तेषां कारणात् अस्माकं मातृभूमिं त्यक्त्वा अन्यत्र यास्यामः चेत् अस्माकं कीर्तिः, अस्माकं यशः कलङ्कितः भवति, अतः अन्यत्र वयं न गच्छामः। यदि अमुं प्रदेशं त्यक्त्वा अन्यत्र यास्यामः तर्हि तत्र विपदः न भवन्ति। कोऽपि निश्चयः अस्ति, कोऽपि निश्चेतुं कोऽपि शक्नोति, मातृभूमिः कदापि न त्याज्या इति राजा वदति। पुनः सर्वे सम्भूय परस्परं मन्त्रयित्वा अन्ततो गत्वा अयं प्रदेशः त्याज्यः इति निश्चित्य अन्यत्र गच्छन्ति। पुनः द्वितीय सर्गे मयूरपत्रं प्रति गच्छन्ति। तत्र मयूराणायं भवति। पुनः सर्वे मिलित्वा तत्र नगरमेकं निर्माय परिश्रम्य नगरमेकं निर्माय तस्य नगरस्य नाम मयूरपट्टणम् इति नामकरणं कृत्वा तत्र निवासं कुर्वन्ति। पुनः द्वितीय सर्गे तस्य परितः
तस्य समीपे एव मयूरपत्तनस्य समीपे एव कोसलराज्यं भवति। तस्य कोसलराज्यस्य भूपतिः राजा अत्यन्तम् ईर्ष्यालुः। मुरं दृष्ट्वा सः युद्धाय सन्नद्धः भवति। अल्पकाले एव एतेषां सम्पत् अत्यन्तं वर्धिता वर्तते। अतः अयं लुण्ठनीयः इति मत्वा सः युद्धाय सन्नद्धः भूत्वा युद्धं करोति। तस्मिन् युद्धे मुरः प्राणान् त्यजति, वीरमरणं प्राप्नोति मुरः। पुनः तृतीय सर्गे मुरस्य अमात्यः, मुरस्य मन्त्री भवति चन्द्रः। यदा मुरः मरणं प्राप्नोति तदा मुरस्य पत्नी गर्भिणी भवति। मुरस्य मरणानन्तरं सा पत्नी पुत्रं प्रसूय तस्य पुत्रस्य दायित्वं चन्द्राय दत्वा, चन्द्रः नाम अमात्याय दत्वा सा प्राणान् त्यजति। तत्र अत्यन्तं रोचकः प्रसङ्गः वर्तते। अमात्यस्य चन्द्रस्य पुनः मुरस्य पत्न्याः मध्ये अत्यन्तं रोचकः प्रसङ्गः। का नाम पतिव्रता, किं तस्याः दायित्वम् इत्यादिकम् अत्यन्तं रोचकतया धर्मबद्धतया चन्द्रः बोधयति। परन्तु विधेः स्वरूपमपि अत्यन्तं रोचकतया तत्र प्रतिपादयति चन्द्रः, अमात्यः चन्द्रः। तथापि निश्चिनोति, पतेः मरणानन्तरं मया कार्यद्वयं करणीयम्। एकं प्रसवः, अनन्तरं गमनम्। अतः प्रसवकार्यं तु सम्पन्नमेव। अतः एतद् दायित्वं चन्द्राय दत्वा अग्निं निर्माय तस्मिन् अग्नौ आत्मदाहं करोति मुरस्य पत्नी। एवं तस्मिन् सर्गे अनन्तरं तृतीय सर्गे सः चन्द्रः, अमात्यः चन्द्रः चन्द्रगुप्तं 5 वर्षाणि गोपयित्वा तस्य पालनं पोषणं कृत्वा 16 वर्षे गार्ग्यमुनेः आश्रमं प्रति तं बालकं नयति। 16 वर्षे। पुनः चतुर्थ सर्गे गार्ग्यमुनिः चन्द्रगुप्तं सकलविद्या पारङ्गतं करोति। अनन्तरं सः यौवने प्रविशति चन्द्रगुप्तः। एकदा तस्मिन् आश्रमे द्वयोः मुनिकन्ययोः मध्ये एकः विवादः भवति। इत्युक्ते चन्द्रगुप्तस्य बालकस्य चन्द्रगुप्तस्य बुद्धिकौशलं प्रतिपादयितुम् एकं सन्निवेशं कल्पयति कविः। इयं कथा अत्यन्तं प्रसिद्धा वर्तते। आश्रमे द्वयोः मुनिकन्ययोः मध्ये विवादः मृगविषये। अयं मृगः मदीयः इति एका वदति, न अयं मृगः मदीयः इति एका वदति। तस्य विवादस्य परिष्कारः चन्द्रगुप्तः अत्यन्तं कौशलेन परिष्करोति। चन्द्रगुप्तस्य प्रकटनाय अमं सन्निवेशं कविः योजितवान्। पुनः पञ्चम सर्गे चन्द्रगुप्तः स्वबुद्धिकौशलेन विवादपरिष्कारं करोति। षष्ठ सर्गे पुनः राजकुमाराणां बुद्धिकौशलपरीक्षणाय मगधेश्वरः एकं पणम् आयोजयति। मगधेश्वरः राजा नन्दः एकं पणम् आयोजयति। किमर्थम् इत्युक्ते राजकुमाराणां कौशलपरीक्षणाय। पुनः पञ्चम सर्गे चन्द्रगुप्तः स्वकीय बुद्धिकौशलेन पञ्जरस्थं सिंहं बहिरानयति। तत् पणं किम् इत्युक्ते एकस्मिन् पञ्जरे सिंहः भवति। पञ्जरम् अनुद्घाट्य सः सिंहः बहिः आनेतव्यः इति पणम्। तस्व बुद्धिकौशलम् उपयुज्य तस्मिन् पणे सः विजेता भवति चन्द्रगुप्तः। पुनः अष्टम सर्गे मगधेश्वरः अत्यन्तं सन्तुष्टः भवति। अस्य बुद्धिकौशलं दृष्ट्वा अनुभूय अत्यन्तं सन्तुष्टः भूत्वा अस्माकम् अन्तःपुरे एव अस्माभिः सह एव निवसतु इति तं प्रार्थयति चन्द्रगुप्तं। चन्द्रगुप्तः पुनः गार्ग्यमुनेः अनुमतिं स्वीकृत्य चन्द्रस्य भृत्यस्य चन्द्रगुप्तस्य अनुमतिं च स्वीकृत्य तत्र मगधेश्वरस्य राज्ञः नन्दस्य अन्तःपुरे एव सः वसति। पुनः तत्र नन्दस्य पुत्राः भवन्ति। राजा नन्दः अत्यन्तं प्रीणाति चन्द्रगुप्तः। तत् ज्ञात्वा तत् श्रुत्वा तत् विलोक्य ये नन्दकुमाराः सन्ति ते सर्वे अपि ईर्ष्यां कुर्वन्ति। अस्मदपेक्षया तम् एव अत्यन्तं प्रीणाति अस्माकं पादाः, अतः अत्यन्तं ईर्ष्यां कुर्वन्ति।
कथञ्चित् अयं चन्द्रगुप्तः अस्माभिः मारणीयः इति एकम् उपायं चिन्तयति। तत्र मुरा इति अन्तःपुर स्त्री वृद्धा महिला एका भवति, अन्तःपुरे एव वसति। सा अमुम् उपायं ज्ञात्वा चन्द्रगुप्ताय निवेदयति, अयि भोः एते नन्दकुमाराः त्वां मारयितुमिच्छन्ति, अतः यथाशीघ्रम् इतः निर्गच्छ इति चन्द्रगुप्तम् आदिशति। सा मुरा इति। पुनः नवमसर्गे सः अरण्यं गच्छति, एकाकी तः अन्तःपुरं परित्यज्य अरण्यं गच्छति। अनन्तरम् अस्माकं भारतदेशः परहस्तगतः वर्तते। तद्दृष्ट्वा चाणक्यः अत्यन्तः भवति। भारतदेशममुं कः वा रक्षति इति प्रतीक्षमाणः भवति। पुनः गार्ग्यमुनिद्वारा चन्द्रगुप्तः अत्यन्तं कुशलः, अतः स एव एतत् कार्यं कर्तुं शक्तः इति ज्ञात्वा चन्द्रगुप्तम् अन्वेषयन् आगच्छति। तत्र नवगे चाणक्यः चन्द्रगुप्तसमीपं गत्वा तम् उद्बोधयति, अयि भोः गुप्त, त्वम् अत्र वनवासाय त्वं न योग्यः। भारतदेशः, भारतमाता मां कः विमोचयति इति प्रतीक्षमाणा वर्तते, अतः मया सह त्वम् आगच्छ इति सः चाणक्यः चन्द्रगुप्तम् उद्बोधयति। चन्द्रगुप्तः आदौ आत्मन्यूनताभावं प्रकटयति। माम् अनुसर्तुं सहोदरः एकोऽपि नास्ति, मयि न कापि शक्तिः वर्तते, तत् कार्यं महत् कार्यं कर्तुम् अहं सक्षमः नास्मि इति आत्मन्यूनतां प्रकटयति। तथापि पुनः चाणक्यस्य उद्बोधनेन अत्यन्तं प्रेरितः भूत्वा सः चन्द्रगुप्तः चाणक्येन सह तक्षशिलां प्रति पुनः 10 सर्गे तक्षशिलां प्रति गच्छति। पुनः 11 सर्गे छात्राः सर्वेपि सम्भूय चाणक्यस्य समीपं गत्वा यः शास्त्रं पाठयन् भवति, तदानीं सर्वे छात्राः सम्भूय उत्थाय, अयि भोः, इदानीं भारतदेशस्य दीनस्थितिं दृष्ट्वा अस्माकं मनस्सु अत्यन्तं दुःखं वर्तते। शास्त्रपाठने अस्माकं मनांसि न रमन्ते। उच्छ्वास निश्वासं कर्तुमपि अस्माकं मनः न ईहन्ते। शास्त्राध्ययनस्य का कथा? शास्त्राध्ययनं वयं न कुर्मः। अधुना विद्या नाम युद्धविद्या एव भवतु, युद्धविद्यामेव शिक्षयतु इति सर्वाणि पुस्तकानि गुरोः समर्प्य ते सर्वेपि युद्धविद्यां शिक्षयन्तु इति प्रार्थनां कुर्वन्ति। अतः चाणक्यस्य समीपं गत्वा मातृदेश विमोचन तीव्र कांक्षां प्रकट्य चाणक्यस्य मार्गनिर्देशनं स्वीकृत्य सर्वे कार्यनिमग्नाः भवन्ति। पुनः 12 सर्गे सर्वे कार्यनिमग्नाः भवन्ति। एकः वटुः आगच्छति चाणक्यस्य समीपम् आगत्य किमपि रहस्यं किञ्चित् वदति। 8 दिनानन्तरम् अहम् आगमिष्यामि इति चाणक्यः इति उक्त्वा तं प्रेषयति। 13 सर्गे चाणक्यः चन्द्रगुप्ताय देशस्य दुस्थितिं प्रदर्श्य मातृदेश विमुक्तये तं प्रेरयति। चन्द्रगुप्तम् अत्यन्तं महत्वपूर्णः सर्गः 13 सर्गः, 14 सर्गः, 15। तत्र देशभक्ति प्रबोधाः पदे पदे अस्माकं कृते ते प्रबोधाः त्रिकालाबाधिताः वर्तन्ते। भूत भविष्यत् वर्तमानकाले अपि तेषां प्रबोधानां प्रासंगिकता अत्यन्तं वर्तते। पूर्ण सर्गाः वर्तन्ते। 15 सर्गे चाणक्यः चन्द्रगुप्तस्य जनानां कृते देशभक्ति प्रबोधः इत्यादिकं तत्र वर्तते। 16 सर्गे चन्द्रगुप्तः स्वीय राजासनं मित्रेभ्यः दत्त्वा अवशिष्ट प्रदेशान् जेतुं जिगमिष्यति। चाणक्यस्य भवति इत्युक्ते तत्र निष्कामभावः। 16 सर्गे चन्द्रगुप्तस्य निष्कामभावः। एकं प्रदेशं जित्वा तस्य प्रदेशस्य सः राजा भवितुं न इच्छति। नाहं राज्यसौख्यानि भोक्तुम् इति किमपि वदति। इत्युक्ते राज्यसौख्यानि भोक्तुम् अहम् एतत् कार्यं न करोमि। भारतदेशस्य विमुक्तये एव एतत् कार्यम् अहं करोमि। एतत् नान्दी एव, अस्य नाट्यस्य नान्दी एव, प्रारम्भः एव। कालान्तरे बहूनि कार्याणि कर्तव्यानि सन्ति इति तस्य कर्तव्यकर्मणि कटिबद्धतां दर्शयति चन्द्रगुप्तः। पुनः 17 सर्गे चन्द्रः चन्द्रगुप्तस्य समीपम् आगत्य मगधदेश परिस्थितिं ज्ञापयित्वा तं राज्यं जेतुं प्रेरयति।
इदानीं सः चन्द्रः यः अमात्यः आसीत् सः चन्द्रः आगत्य तत्र मगधदेशस्य कीदृशी स्थितिः वर्तते, नन्दराज्यस्य ये पुत्राः सन्ति ते कथं पालयन्ति मगधराज्यम् इत्यादिकं सर्वं वर्णयति। अतः सर्गे चन्द्रगुप्तः गुरुणा दत्तं पर्वतेश्वर सेनां स्वीकृत्य मगधराज्यं जेतुं त्रिवेणीसङ्गम देहली मार्गे गच्छन् भवति। तदानीं मगधदेशस्य स्थितिं ज्ञात्वा चन्द्रगुप्तः स्वसेनया सह तं जेतुं गच्छति। 19 सर्गे तत्र पुरवर्णना, नगरवर्णना, सूर्योदयवर्णना, चन्द्रोदय इत्यादि वर्णना प्राधान्यः अयं सर्गः वर्तते। 20 सर्गे ततः स्वसेनया सह चन्द्रगुप्तः काशीं प्रविश्य दानधर्मादि पुण्यकार्याणि आचर्य मगधदेशं प्राप्नोति। पुनः 19 सर्गे चन्द्रगुप्तः नन्दपुत्रान् मारयित्वा बिन्दुमतीं विवाहं कृत्वा चाणक्यस्य आशीर्वादेन मगधसिंहासनम् अधितिष्ठति। इयं संक्षिप्तकथा। पुनः अस्य काव्यस्य प्रेरणाकारणं देशभक्तिः भवति। अनेके महर्षयः, योगिनः, पतिव्रताः अस्मिन् देशे संचारं कृतवन्तः। तादृश सनातन संस्कृतियुक्ता एषा वेदभूमिः वर्तते। तादृशस्य भारतदेशस्य उपरि यवनानाम् आक्रमणं तदानीन्तन परिस्थितीनां च प्रभावेण आधुनिकयुगपर्यन्तं क्षीयमाणां भारतदेशस्थितिं दृष्ट्वा कवि अत्यन्तं खिन्नः जातः। अत एव देशभक्ति प्रबोधं कर्तुम् एतत् काव्यं कविना रचितं वर्तते। एकदा यवनानां दण्डयात्रा कारणात् भारतदेशस्य पालकानां देशभक्तिराहित्यात् स्वार्थपरत्वाच्च देशः दुर्गतिं प्राप। तादृश दुर्गतेः विमुक्षाय देशरक्षणाय च चाणक्य चन्द्रगुप्तौ अनेकान् प्रयत्नान् अकुर्वन्। एतत् सर्वं कवेः हृदयम् आचकर्ष। तत्फलमेव एतत् गौरीचन्द्रोदयं महाकाव्यम्। अस्मिन् काव्ये देशभक्ति प्रबोधाः, देशभक्तानां सूक्तयः, देशस्य स्वरूपं, देश सनातन सम्पत् भूयो भूयः प्रत्यक्षः भवन्ति। अत्र देशः इत्युक्ते न केवलं नद्यः, पर्वताः, अपि तु केवलं न भूखण्डः। कविः वदति भाषा, भक्तिः, सभ्यता, संस्कृतिश्चेत् केवलं देशसंरक्षणं नाम केवलं भूभागस्य संरक्षणं न, पर्वतानां संरक्षणं न, समुद्राणां संरक्षणम्, अपि तु देशस्य भाषायाः संरक्षणं, सभ्यतायाः संरक्षणं, संस्कृतेः संरक्षणं, सा एव भवति वास्तविक संरक्षणम् इति कविः अस्मान् उद्बोधयति। पुनः नेतृत्वं कुर्मः। अत्र चाणक्य चन्द्रगुप्तयोः मध्ये काव्यस्य कः नायकः इति सन्देहः भवति। आनन्दानुभूतेः प्रमुखं साधनं भवति। आनन्दानुभूतिः रसास्वादनं मूलं भवति। अर्थात् रसास्वादनादेव आनन्दानुभूतिः भवति। अत एव काव्यप्रकाशे आचार्य मम्मटाचार्यः वदति सज्जननिर्वृतये। तस्य व्याख्यानं करोति सकल प्रयोजन मौलीभूतं समनन्तरमेव रसास्वादन समुद्भूतं विगत वेद्यान्तरमानन्दम् इति। तथैव तैत्तिरीयोपनिषदि उक्तमस्ति रसो वैसः रसह्वेवायं लब्ध्वानन्दे भवत्येवम् उक्तमस्ति। अतः रसस्य भवति। अर्थात् रसः कथा, रसस्य आधारः कथा भवति। कथा प्रधान पात्रं परितः परिभ्रमति। अतः प्रधान पात्रं कः भवति? नायकः भवति। अतः नायकः कः इति अस्माभिः विचारणीयं भवति। अतः चाणक्यः देशभक्तः, धर्मतत्परः, एवं चन्द्रगुप्तः अपि देशभक्तः, धर्मतत्परः भवति। अतः कः नायकः इति निश्चेतुं किञ्चित् कष्टकरमेव भवति। चाणक्यस्य चाणक्यवीरः उदाहरणमेकं पश्यामः। राजा राज्यं राजनीतिश्चेत्
धर्मस्यार्थे धर्ममूलं हि सर्वं धर्मो विश्वस्य प्रतिष्ठेति वेदाः पूर्वे चैनं धारणात् धर्ममाहुः। राज्यं राजनीतिः धर्मस्यार्थे एव भवतु, धर्मः एव सर्वोत्कृष्टः इति सः बोधयति। पुनः धर्मः साक्षात् लक्षणं धर्मिणस्य धर्मिनाशो हि नित्यः इति धर्मं विहाय धर्मिणः स्थितिः न भवति। इत्युक्ते अग्निः वर्तते दाहन शक्तिः धर्मः, यदि अग्नौ दाहन शक्तिः नास्ति तर्हि अग्नेः स्थितिः भवति वा? अतः धर्मं विहाय धर्मिणः स्थितिः न भवति। देश संरक्षणम् अस्माकं परमधर्मः, तं धर्मं विहाय धर्मिणः स्थितिः न भवति इति पदे पदे धर्म विषये सः बोधयति। अतः धर्मवीरः चाणक्यः। पुनः चन्द्रगुप्तः अपि तादृशः एव। सः वदति, नाहं राज्यं राज्यसौख्यानि भोक्तुं हत्वा म्लेच्छान् प्राप्तवान् स्वस्य हेतोः पर्यावर्तं मुक्तमात्याचिकीर्षो नाट्यस्यादौ पूर्वरङ्गो ममायम्। ते तस्य चन्द्रगुप्तस्य मित्राणि वदन्ति, अयि भोः अस्य प्रदेशस्य भवान् राजा भवतु इति, परन्तु सः तिरस्करोति। वदति, नाहं राज्यं राज्यसौख्यानि भोक्तुं अहम् एतत् कार्यं न अकरवम्। हत्वा म्लेच्छान् प्राप्तवान् स्वस्य हेतोः, म्लेच्छान् हत्वा मत्कृते म्लेच्छान् अहं न मारितवान्। आर्यावर्तं मुक्तमात्याचिकीर्षः नाट्यस्यादौ पूर्वरङ्गो ममायम्। अयम् आरम्भः एव, मया कर्तव्यानि कर्माणि इतोपि सन्ति, तदर्थम् अहं गच्छामि इति तदपि तिरस्करोति। पुनः एकस्मिन् सन्दर्भे वदति, माता पृथ्वी पुत्रकोऽहं पृथिव्याः इत्यस्तावित् यां ऋषिः प्रागथर्वा सास्मन्माता भारतोर्वी पवित्य नित्योपास्या सर्वधनः समेषाम् इति स्वकीयां देशभक्तिं सः प्रकटयति। एवं रूपेण वयम् आमूलाग्रं परिशीलयामः चेत् चन्द्रगुप्ते अपि धर्मवीरता वर्तते, चाणक्ये अपि धर्मवीरता वर्तते। परन्तु सूक्ष्मदृष्ट्या वयं परिशीलयामः चेत् चाणक्यः धर्मवीरः, चन्द्रगुप्तः धर्मवीरः युद्धवीरश्च। चाणक्यः युद्धं न करोति, मार्गं दर्शयति, परन्तु चन्द्रगुप्तः युद्धमपि करोति। चाणक्यः मन्त्रकुशलः, चन्द्रगुप्तः कर्मकुशलः। चाणक्यः चिन्तनं चेत् चन्द्रगुप्तः आचरणम्। प्रयत्नः चाणक्यस्य पुनः चन्द्रगुप्तस्य, तथापि फलं केन अनुभुक्तं? चन्द्रगुप्तेनैव। इत्युक्ते फलं चन्द्रगुप्ताय गतम्। अतः चाणक्ये चन्द्रगुप्ते च देशभक्तिः धर्मवीरश्च समानौ स्तः। परं चन्द्रगुप्ते मुख्यभेदः युद्धवीरोऽपि वर्तते। अतः राज्यरूप फलानुभवः अपि चन्द्रगुप्ते एव वर्तते। राजा अमात्ययोः प्राधान्यं राज्ञः एव इति सर्वैः विदितविषयः। अतः आसमाप्ति परिशीलनेन चाणक्य उपनायकरूपेण चन्द्रगुप्तं प्रधाननायकरूपेण अङ्गीकर्तुम् उचितमिति इति प्रतिभाति। वीररसप्रधानस्य काव्यस्य रसाश्रयनायकः चन्द्रगुप्तः एव इति निष्कर्षः। कविः अस्य काव्यस्य मौर्यचन्द्रोदयम् इति नामकरणं कृत्वा अमुम् अभिप्रायं सोऽपि प्रकटितवान्। अतः भूमिकायामपि लिखितं वर्तते, मौर्यवंशस्थापकस्य सम्राट् चन्द्रगुप्तस्य चाणक्यशिष्यस्य चरितामृतचयेनैव यदा सर्गात्मक 21 महाघटाः पूर्णाः सञ्जाताः, मौर्येषु चन्द्रस्यैव चन्द्रगुप्तस्य महान्तम् उदयनमेव कवयित्वा प्रबन्धोऽयं समाप्तिं नीतः इति कविः अमुमेव अभिप्रायं प्रकटयामास। एवं रूपेण अस्मिन् काव्ये नायकः चन्द्रगुप्तः, उपनायकः चाणक्यः इति वक्तुं शक्यते। पुनः रसविचारं यदि वयं कुर्मः चेत् अत्र वीररसस्य 4 भेदाः वर्तन्ते। दानवीरः, धर्मवीरः, युद्धवीरः इति।
अत्र धर्मवीरः प्रधान अंगिरसः वर्तते। वीररसस्य उत्साहः स्थायी भावः। तस्य लक्षणं परपराक्रम दानादि स्मृतिजन्म औन्नत्याख्यः उत्साहः इति तस्य लक्षणं वर्तते। आलम्बनम् यथा पूर्वं निरूपे वीररसे धर्मयुद्धवीरयोः स्थायी भावः यवन पराक्रमादि स्मृतिजन्म चंद्रगुप्ते वर्तते। सः उत्साहः चंद्रगुप्ते वर्तते। अतः चंद्रगुप्तः आलम्बनविभावः। एवमेव उपनायकः चाणक्येऽपि धर्मवीरसम्बद्धः उत्साहः दरीदृश्यते। तत्र उद्दीपनविभावाः के इत्युक्ते एकवारं चाणक्यः चंद्रगुप्तम् उद्दिश्य वदति, उदयं ते स्वमोक्षाय स्फारतारं प्रतीक्षते सत्वं भोस्ति च तरसा मृगाभि। एवं तत्र देशस्य दुस्थितिं दर्शयित्वा तत्र चंद्रगुप्ते विद्यमानम् उत्साहं निद्रावस्थायां विद्यमानम् उत्साहं प्रेरयति चाणक्यः। अतः तत्र एते सर्वेपि उद्दीपनविभावाः भवन्ति। पुनः अनुभावाः। चाणक्यस्य सविधे छात्राणां चेष्टाः इत्युक्ते सर्वे छात्राः सम्भूय चाणक्यस्य समीपं गत्वा वदन्ति, शास्त्राणि शास्त्रेष्वधुना रमन्तां विद्यारमन्ताम् अधियुद्धविद्यं स्वैरं रमन्तां च तवाङ्घ्रि तल्पे तावत्तवामूनि च पुस्तकानि। इदानीं विद्या नाम युद्धविद्या एव भवतु, ये शास्त्र पठने अस्माकं मनांसि न रमन्ते, अतः इत्युक्त्वा गुरोः अङ्घ्रि तले पुस्तकानि समर्पयन्ति। एते सर्वे अपि अनुभावाः भवन्ति। व्यभिचारी भावाः के इत्युक्ते यवनानाम् आक्रमणात् विकृतरूपां प्राप्तं भूमिं दृष्ट्वा ग्लानिः, यवनानाम् उपरि ईर्ष्याकोपादयः व्यभिचारी भावाः अत्र काव्ये सर्वत्र दरीदृश्यन्ते। पुनः अत्र एवं रूपेण अस्य काव्यस्य अंगिरसः धर्मवीरः। पुनः अंगरसः भयानकः, रौद्रः, अद्भुतः, करुणः, शान्तः इत्यादयः अंगिरसाः अस्मिन् काव्ये वर्तन्ते। पुनः काव्यसौन्दर्यं किञ्चित् परिशीलयामः। तत्र अनेके विशिष्ट अलङ्काराणां प्रयोगः कविना कृतः वर्तन्ते। पुनः अत्र वैदर्भी रीतिः, द्राक्षापाकः पठन समनन्तरमेव अर्थबोधः भवति, अतः अत्र द्राक्षापाकः वर्तते, वैदर्भी रीतिः वर्तते। पुनः विशिष्ट अलङ्कारान् वयं पश्यामः। आभिमुख्यं गतं धीरं दृष्ट्वा तिष्ठन्ति पृष्ठतः धावन्तं चानुधावन्ति सुनिवृत्ता विपत्तयः इति वदति। यदा पिप्पलीवन प्रजाः सर्वे सम्भूय राज्ञः समीपं गत्वा वदन्ति अमुं प्रदेशं त्यक्त्वा अन्यत्र यास्यामः इति, तदानीं राजा वदति, आभिमुख्यं गतं धीरं दृष्ट्वा तिष्ठन्ति पृष्ठतः धावन्तं चानुधावन्ति सुनिवृत्ता विपत्तयः। यथा श्वानः धावदेव विपत्तयः अपि वयं धावनं कुर्मः चेत् ते अनुधावन्ति इति शुनकस्य विपत्तीनां च तत्र तुलना कृता वर्तते। अत्र उपमालङ्कारः। पुनः अर्थान्तन्यासालङ्कारः अपि वर्तते। तत्र देशे नवस्तव्यं यः स्यान् नित्यम् उपद्रुतः अशान्तेः स्थले वासः मनक्षोभाय सन्ततम्। इत्युक्ते यत्र शबराक्रान्ताः खिन्नाः पिप्पलीवन प्रजाः मुरमुद्दिश्य एवं कथयन्ति, नित्यम् उपद्रुते प्रदेशे पिप्पलीवने अस्माभिः नवस्तव्यम् इति विशेषमुक्त्वा अशान्ते स्थले वासः सन्ततं मनः क्षोभाय भवति इति सामान्येन समर्थनं कृतम्। अतः अत्र अर्थान्तन्यासालङ्कारः वर्तते। पुनः ऐतिह्यालङ्कारं विशेषालङ्कारः वर्तते। शक्तिं कलावत्र वदन्ति संघे विदाम्बरात्वत् सदृशाः मुनीशाः अतो मुहुर्नः पुरतस्तदर्थे पूर्वं भवानाः निजां विधित्साम् इति वदति। अत्र संघे शक्तिः कलौ युगे इति वाक्यं सुप्रसिद्धं वाक्यं वर्तते। इति यत्र
चरित्रलोक प्रवादादि प्रमाणेन विषय समर्थनं क्रियते तत्र ऐतिह्यालङ्कारः इति वयं जानीमः। अतः संघे शक्तिः कलौ युगे इति लोकवादम् अत्र वदन्ति इति पदाभ्याम् उदाहृत्य संघबल सम्पादने विचिकित्सा प्रदर्शिता इति अत्र ऐतिह्यालङ्कारः वर्तते। पुनः स्मृति प्रमाणालङ्कारः, स्मृत्यलङ्काराः, विशेषालङ्काराः अपि वर्तन्ते। अत्र वस्तुतः यानि महाकाव्यानि सन्ति कवयः केवलं नाम लिखन्ति, महाकाव्यम् इति न लिखन्ति, परन्तु मौरिचन्द्रोदय महाकाव्ये कविः स्वयं लिखति मौरिचन्द्रोदय महाकाव्यम् इति। तत्र महाकाव्यस्य लक्षणं सम्पूर्णतया तत्र घटितं वर्तते। एवं रूपेण एतत् काव्यं प्रभुदत्तस्वामिनः याः कृतयः वर्तन्ते ताः कृतयः भूतभविष्यत् वर्तमानकालेऽपि अस्य समाजस्य कृते अत्यन्तम् उपयोगाः भवन्ति। अस्य एतेषां प्रासङ्गिकता सर्वदा भवति इति उक्त्वा विरमामि। धन्यवादः। धन्यवादाः आचार्याः। भवती सम्यक् रूपेण प्रभुदत्तस्वामिनः कृतिविषये आलोचनां कृतवती। आलोचना प्रसंगे कवेः परिचय विषये भवती उक्तवती। कवेः जन्म 1893 ख्रीष्टाब्दे उत्तर प्रदेशे मेरठ जनपदे अभवत्। माता आसीत् मनुदेवी, पिता प्रतापदत्तः। वैष्णव परिवारे अस्य कवेः जन्म आसीत्। व्याकरण साहित्य शास्त्रे कृतभरि परिश्रमाः इमे कवयः आसन्। कवेः कृति विषये भवती यथा उक्तवती तत्र पूर्व भारतम् इति महाकाव्यम् अस्मिन् विषये भवती सम्यक्तया आलोचितवती। तत्र पूर्व भारतं महाकाव्ये तत्र 21 सर्गाः सन्ति, 1415 श्लोकाः सन्ति। तत्र कथम ऐतिहासिक घटनाम् आधारीकृत्य रचितम् इदं काव्यम्। पुनश्च तत्र देवकी वेदनं तत्र कथं कंस देवक्याः उपरि अत्याचारं कृतवान् आसीत् तस्मिन् विषये अत्र वर्णनमस्ति। रामार्च कुसुमाञ्जलि अस्मिन् विषये अपि भवती आलोचितवती। तत्र समग्र रचनासु राष्ट्रीय ऐक्यं वा राष्ट्रीय प्रीतिः वर्धनार्थं तत्र कवेः उद्देश्यमासीत्। पुनश्च मौर्य चन्द्रोदयम् अस्मिन् महाकाव्ये 21 सर्गाः। तत्र चन्द्रगुप्तस्य चरितं मुख्यतया अत्र वर्णनीयः विषयः वर्तते। चन्द्रगुप्तः दासीपुत्रत्वेन ब्रुसलः अर्थात् शूद्रः, तस्मिन् विषये स कथं राजा भविष्यति अस्मिन् विषये महान् तर्कः प्रचलति। तत्र देशभक्ति प्रबोधयितुं कविना इदं काव्यं रचितं। देशभक्ति प्रबोधः देशस्य रक्षणम् अस्य काव्यस्य उद्देश्यं महत्वं। पुनश्च प्रतिसर्गं किं विषयवस्तु वर्तते अस्मिन् विषये भवती सम्यक्तया आलोचितवती। अत्र मन्ये अस्माकं ये श्रोतारः ये सर्वे गवेषकाः तेषां सम्यक्तया बोधः भवति स्म, अत्र नास्ति सन्देहस्य लेशः। पुनश्च तत्र मौर्य चन्द्रोदयम् इति काव्ये नायकः कः अस्मिन् प्रसंगे भवती तत्र धर्मवीरः युद्धवीरः, चाणक्यः भवति धर्मवीरः, पुनश्च चन्द्रगुप्तः भवति धर्मवीरः अपि च युद्धवीरः। पुनश्च देशभक्ति अस्ति चाणक्यस्य समीपे, चन्द्रगुप्तस्य समीपेपि देशभक्ति भवति। तर्हि कथं कः वा अत्र नायकः भवितुमर्हति अस्मिन् विषये महती चर्चा भवत्या विहिता। पुनश्च सिद्धान्ततया चाणक्यः उपनायकः, चन्द्रगुप्तः नायकः। अत्र वीररसप्रधानम् इदं काव्यं। तत्र उत्साहः भवति, स्थायी भाव अस्मिन् विषये भवति सम्यक् रूपेण आलोचितवती। पुनश्च अत्र चन्द्रगुप्तः आलम्बन विभावः, तत्र उद्दीपन विभावः के अस्मिन् विषये आलोचितवती भवति। तत्र अनुभाव, व्यभिचारी भाव, तत्र व्यभिचारी भाव जवनानाम् आक्रमणं भवति प्रतिपादितवती। तत्र काव्य सौन्दर्य विषये आलोचना प्रसंगे तत्र उक्तवती वैदर्भी रीति वर्तते, द्राक्षापाकः अत्र वर्तते। पाठमात्रेण एव बोधः भवति।
प्राधान्यम उपमा अलंकारस्य प्राधान्यम अत्र वर्तते। पुनश्च जा लोकोक्ति सम्यक् आलोचितवती मन्ये सर्वे हेतु भवतीनां कृते व्यासकृतिवादः साधुवादं कृतज्ञतां विनिवेदयामि। अत्र ये सर्वे ते सर्वे विद्वांसः गवेषकाः मार्गदर्शकाः यथा भवन्तः श्रुतवन्तः इतः पूर्वं श्री ललिताराणी महोदया अस्माभिः सह सन्ति, डॉक्टर सोनेली महोदया सन्ति, मंजू अस्माभिः संयोजिति कृष्णपाठी महोदया अस्माकं विद्यालय डॉक्टर हरिदास सूत्रधर महोदयाः, तत्र नारायणन नम्बोदरी महोदयाः केरलतः संयोजिताः सन्ति, प्रह्लाद जोशी महोदया अस्माभिः सह संयोजिताः सन्ति, प्रभांशुपाल महोदयाः अस्माकं संस्कृत एक्सप्रेस महोदयाः, आचार्याः सत्यनारायण आचार्य महोदयाः सन्ति, मातृकल्पः सावित्री सत्पथी महोदयाः सन्ति, तत्र उमाकान्त पण्डा महोदयाः, सुजित मिश्र महोदयाः अस्माभिः सह संयोजिताः सन्ति। एतदतिरिक्तं बहवः शोधछात्राः अपि अस्माकं रायगंज विश्वविद्यालयतः संयोजिताः सन्ति। एते सर्वे श्रोतारः धैर्यपूर्वकं भवतीनां तत्र विषयवस्तु श्रुतवन्तः इति हेतोः एतेषां समेषाम् उपस्थितानां श्रोतृवर्गाणां व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति, यदि कापि सूचना तिष्ठेत् तर्हि अस्माकं समन्वयकाः अत्र सूचनां दास्यन्ति इति। समन्वयकाः धन्यवादाः मोहला महोदयाः। शोभनतया एव कामाख्याम्मा महोदया विषयवस्तु उपस्थापितं। नवीन गवेषकाणां कृते दिग्दर्शनमपि तया कृतं। कथमिति कृते एकस्य महाकाव्यस्य यदा गवेषणं क्रियते आलङ्कारिकदृष्ट्या के विषयाः तत्र सन्ति, अतएव गवेषणाधारा इति कथनेन कथं गवेषणं भवेत्, पुनश्च भविष्यत्काले किं भवेत् तस्मिन् विषये सूचना प्रदेया अस्ति। एतदर्थम् एकस्य महाकाव्यस्य सम्यक् अनुशीलनं तया कृतं। तदनन्तरं तत् अतिरिच्य अन्यानि अपि काव्यानि सन्ति आचार्याणां देवदत्त महोदयानाम्। अतः तेषां काव्यानाम् उपरि चर्चा वयं कर्तुं शक्नुमः। पुनश्च सामग्रिकतया तत्र यथा हि आलङ्कारिकविश्लेषणं कृतं, तत्र सामाजिकमहत्त्वं किम् अस्ति, दार्शनिकमहत्त्वं किम् अस्ति, तदपि एकस्मिन्नेव काव्ये तत्रैव महाकाव्ये वयं कर्तुं समर्थाः भविष्यामः। एतदर्थं कामाख्याम्मा कृते बहुशः धन्यवादाः। आगामिनि भानुवासरे पुनश्च पश्यामः। आगामिनि भानुवासरे मन्ये प्रीति पूजारा महोदया किमपि गुर्जरदेशीयं काव्यमुरळि कृते वदिष्यन्ति। अस्तु, इदानीं समयः सञ्जातः। अहम् अनुरुन्धे उमाकान्तपण्डा महोदयाः एव शान्तिमन्त्रम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरि ओम। वेदाहमेतं पुरुषं महन्तं आदित्यवर्णं तमसा पुरस्तात् तुमेकविदित्वा मृत्युमयीति नान्या पन्थाभि यतेऽयनाय। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अन्मित्य विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु
भवन्तु सुखिनः भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु जयतु भारतम सर्वेभ्यो नमो नमः जयतु अनुसंधानम जयतु व्यासायनम सर्वेभ्यो नमो नमः।